ജ ആത്മാഷ്ടക്കം പഠിസ്ഥ ബാലസുബ്രഹ്മണ്യം കലവലപല്ല അനേകാതികം ദ്വന്ദ്ശൂന്യം വിശുദ്ധം നിത സുശാന്തം ഗുണാതീതമേകം सदा निष्प्रपञ्चं मनोवागतीतं मनोवागतीतं चिदानन्दरूपं भजेमस्वरूपं सदा स्वप्रभं दुःखहीनं यमेयं निराकारम् अत्युज्ज्वलं भेदहीनम् स्वसंवेद्यमानन्दमाद्यम् निरीहम् चिदानन्दरूपम् भजेमस्वरूपम् अहम् प्रत्ययत्वात् अनेकांतिकत्वात् अभेदस्वरूपात् स्वतःसिद्धभावात् अनन्याश्रयत्वात् सदा निष्प्रपञ्चं सिच्चिदानन्दरूपं भजेमस्वरूपम् अहम् ब्रह्मभासादिमत्कार्यजातं स्वलक्ष्ये अद्वये स्फूर्तिशून्ये परे च विलाप्य प्रशान्ते सदैवैकरूपे चिदानन्दरूपं भजेम स्वरूपं चिदानन्दरूपं भजेम स्वरूपम् अहं ब्रह्मभावो हि अविद्याकृत् हवि अविद्याकृतत्वात् विभिन्नात्मकं भोक्तृभोग्यात्मबुद्ध्या जडं सम्बभूवै पुंस्त्र्यात्मना यत् चिदानन्दरूपम् भजेमस्वरूपम् अनित्यं जगत्सिद्विवर्तात्मकम् यत् विशोध्यस्वतः सिद्धचिन्मात्ररूपम् विहायाखिलम् यन्निजाज्ञानसिद्धम् चिदानन्दरूपम् भजेमस्वरूपम् स्वभासा सदा यत्स्वरूपम् स्वदीप्तं निजानन्दरूपाद्य रूपाद्या निजानन्दरूपादि यदानन्दमात्रम् स्वरूपानुभोग्या सदा यत्स्वमात्रम् चिदानन्दरूपम् भजेम स्वरूपम् जगन्नेति वा खल्वितम् ब्रह्मवृत्या निजात्मानमेव यत् अभिन्नम् सदा निर्विकल्पम् प्रशान्तम् चिदानन्दरूपम् भजेम स्वरूपम् निजात्माष्टकं ये पठन्तीह भक्ताः सदाचारयुक्ताः स्वनिष्ठाः प्रशान्ताः भवन्तिह ते ब्रह्मवेदप्रमाणात् तथैवासिषा निश्चितं निश्चितं मे